अब्रवीत् परं परमब्रवीत् अब्रवीत् परं वृणै वृणै परमब्रवीत् अब्रवीत् परं वृणै मह्यं मह्यं वृणै वृणै मह्यं च मह्यं वृणै वृणै मह्यं च चैवैव च चैवैष एष एव च चैवैषः एष मित्राय मित्रायैष एष मित्राय च मित्रायैष एष मित्राय च सह सह च सह गृह्यादै गृह्यादै सह च सह गृह्यादै गृह्याता इति गृह्यादै गृह्याता इति तस्मात् तस्मात् इति गृह्यादै गृह्याता इति तस्मात् अस्मान् मैत्रावरुणो मैत्रावरुणस्तस्मात् तस्मान् मैत्रावरुणः सह सह मैत्रावरुणस्तस्मात् तस्मान् मैत्रावरुणः सह मैत्रावरुण इति मैत्रावरुणः गृह्यते तस्मात् तस्मात् गृह्यते तस्मात् राज्ञा राज्ञा तस्मात् गृह्यते तस्मात् राज्ञा राज्ञा राजानुगुं राजानुगुं राज्ञा राज्ञा राजानमगुं शुभुवागुं शुभुवा राजानुगुं राज्ञा राज्ञा राजानमगुं शुभुवा घ्नन्ति वैश्येन वैश्येन घ्नन्त्यगुं शुभुवागुं शुभुवाघ्नन्ति वैश्येन घ्नन्ति वैश्येन वैश्येन घ्नन्ति घ्नन्ति वैश्येन वैश्यं वैश्यं वैश्येन घ्नन्ति घ्नन्ति वैश्येन वैश्यं वैश्यं शूद्रेण शूद्रेण वैश्यं वैश्यं शूद्रेण शूद्रं शूद्रं शूद्रेण वैश्यं वैश्यं शूद्रेण शूद्रं शूद्रन्न शूद्रं शूद्रन्न वै वैन शूद्रं शूद्रन्न वै वा इदमिदं वै वा इदं दिवादिवेदं वै वा इदं दिवा दिवानन दिवादिवानन कन्न कन्न दिवादिवाननक्तम् नक्तमासीदासीन्नक्तमासीदप्यावृत्तमप्यावृत्तमासीन्नक्तन्नक्तमासीदप्यावृत्तम् अप्यावृत्तन्ते देव्यावृत्तमप्यावृत्तन्ते देवा देवास्तेऽप्यावृत्तमप्यावृत्तन्ते देवाः ते देवा देवास्ते ते देवा मित्रावरुणौ मित्रावरुणौ देवास्ते ते देवा मित्रावरुणौ मित्रावरुणावब्रुवन् मित्रावरुणौ मित्रावरुणावब्रुवन् इदमिदमब्रुवन् मित्रावरुणौ मित्रावरुणावब्रुवन् इदम् अब्रुवन् इदमिदमब्रुवन् अब्रुवन् इदन्नो न इदमब्रुवन् अब्रुवन् इदन्नः नो विनो नो विवासगतं वासगतं विनो नो विवासगतं वासगतमिति वासगतं वासगतमिति तौ ताविति वासगतं वासगतमिति तौ तावप्रोतामप्रोतान्तौ तावप्रोताम्बरं वरमप्रोतान्तौ तावप्रोताम्बरम् परं वृणावहै वरं वरं वृणावः एक एको वृणावहै वरं वरं वृणावः एकः एक एवैवैक एक एवावदावदेवैक एक एवावत् आवत्पूर्व आवदावत्पूर्वो ग्रहो ग्रहः पूर्व आवदावत्पूर्वो ग्रहः
ग्रहो गृह्यातै गृह्यातै ग्रहः पूर्वः पूर्वो ग्रहो गृह्यातै ग्रहो गृह्यातै गृह्यातै ग्रहो ग्रहो गृह्याता इति गृह्यातै ग्रहो ग्रहो गृह्याता इति गृह्यातै गृह्याता इति तस्मात् तस्मादिति गृह्यातै गृह्याता इति तस्मात् इति तस्मात् तस्मादिति तस्मादैन्द्रवायव ऐन्द्रवायवस्तस्मादिति तस्मादैन्द्रवायवः ऐन्द्रवायवस्तस्मात् तस्मादैन्द्रवायवः पूर्वः पूर्व ऐन्द्रवायवस्तस्मात् तस्मादैन्द्रवायवः पूर्व ऐन्द्रवायवः पूर्वः पूर्व ऐन्द्रवायवः पूर्वो मैत्रावरुणान् मैत्रावरुणात् पूर्व ऐन्द्रवायवः पूर्वो मैत्रावरुणात् पूर्वो मैत्रावरुणान् मैत्रावरुणात् पूर्वः पूर्वो मैत्रावरुणात् गृह्यते गृह्यते मैत्रावरुणात् पूर्वः पूर्वो मैत्रावरुणात् गृह्यते मैत्रावरुणान् मैत्रावरुणात् गृह्यते प्राणाभानो गृह्यते मैत्रावरुणान् मैत्रावरुणात् गृह्यते प्राणाभानो मैत्रावरुणादिति मैत्रावरुणात् प्राणाभानो गृह्यते प्राणाभानो हि प्राणाभानो गृह्यते प्राणाभानो हि प्राणापानौ हि प्राणापानौ प्राणापानौ ह्येतावेतौ हि प्राणापानौ प्राणापानौ ह्येतौ ह्येतावेतौ हि ह्येतौ यद्यदेतौ हि ह्येतौ यत् यदुपागस्वन्तर्यामौ यद्यदुपागस्वन्तर्यामौ मित्रो मित्र उपागस्वन्तर्यामौ यद्यदुपागस्वन्तर्यामौ मित्रः मित्रो मित्रो उपागस्वन्तर्यामो मित्रो हरः मित्रो उपागस्वन्तर्यामो मित्रो उपागस्वन्तर्यामावित्युपागुंसो अन्तर्यामौ हरः मित्रो मित्रो हरजनगदजनगः मित्रो मित्रो हरजनगदजनगद हर हरजन जत्वरुणो वरुणो जनगद हर हरजन जत्वरुणः वरुणो रात्रिं रात्रिं वरुणो रात्रिं ततस्ततो रात्रिं वरुणो रात्रिं ततः ततो वै वै ततस्ततो वा इदमिदं वै ततस्ततो वा इदम् इदं विवीदमिदं यौच्छदौ छद्वीदमिदं यौच्छत् औच्छद्यद्यदौच्छदौच्छद्यन्मयीत्रावरुणो मयीत्रावरुणो यदौच्छदौच्छद्यन्मयीत्रावरुणः मैत्रावरुणो गृह्यते गृह्यते मैत्रावरुणो मयीत्रावरुणो गृह्यते व्युष्कै व्युष्कै गृह्यते मैत्रावरुणो मयीत्रावरुणो गृह्यते व्युष्कै गृह्यते व्युष्कै व्युष्कै गृह्यते गृह्यते व्युष्कै देवाश्विनावश्विनौ देवाश्विनावब्रुवन् अश्विनावब्रुवन् भिषजौ भिषजावब्रुवन् भिषजौ वै भिषजावब्रुवन् भिषजौ वै भिषजौ वै स्थस्थो वै भिषजौ वै स्थस्थो वै स्थगिदमिदग्रस्थो वै स्थगिदं स्थस्थ इदं यज्ञस्य शिरो यज्ञस्य शिरः शिरो यज्ञस्य प्रतिशिरो यज्ञस्य शिरः प्रतिशिरः प्रतिधत्तं प्रतिशिरः प्रतिधत्तं प्रतिधत्तमिति धत्तमिति दत्तमिति ग्रहो वृणामहे वरं वृणामहे ग्रहः
गृणामहे गृणामहे ग्रह एवैव ग्रहो गृणामहे गृणामहे ग्रह एव एवैव ग्रहो ग्रह एव नौ नामेव ग्रहो ग्रह एव नौ देवनौ नामेवैव नामत्रात्र नामेवैव नामत्रा नामत्रात्र नौ नामत्राप्यप्यत्र नौ नामत्रापि गृह्यतामप्यभिगृह्यतामिति गृह्यतामप्यभिगृह्यतामिति
गृह्णन् तस्मात् वैष्णवमाने तस्मात् गृह्णन् तस्मात् वैष्णवमाने तस्मात् वैष्णवमाने स्तुते वैष्णवमाने तस्मात् वैष्णवमाने स्तुते वैष्णवमाने स्तुतः स्तुते वैष्णवमाने स्तुतः विदुषैवमेवं विदुषा बहिष्पवमानो विदुषा बहिष्पवमानो उपसत्यो बहिष्पवमानो विदुषा बहिष्पवमानो उपसत्यो बहिष्पवमानो उपसत्यो पवित्रं उपसत्यो बहिष्पवमानो उपसत्यो पवित्रं बहिष्पवमान इति उपसत्यो पवित्रं उपसत्यो पवित्रं वै पवित्रं उपसत्यो पवित्रं वै पवित्रं वै बहिष्पवमानो वै पवित्रं वै बहिष्पवमानः आत्मानं बहिष्पवमानो वै आत्मानं बहिष्पवमानो आत्मानमेवैवात्मानं बहिष्पवमानो आत्मानमेव आत्मानमेवैवात्मानमात्मानमेव पवयते एवात्मानमात्मानमेव पवयते ब्राह्मणे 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 भेषजं
तेन तेन भेषजमेवैव भेषजं तेन तेन भेषजं तेन करोति तेन भेषजं तेन करोति तेन करोति समर्थुकं करोति तेन करोति समर्थुकं करोति समर्थुकमस्यास्य समर्थुकं करोति समर्थुकमस्य समर्थुकमस्य कृतमस्य समर्थुकमस्य समर्थुकमिति नमस्कास्य कृतं भवति कृतमस्यास्य कृतं भवति कृतं भवति ब्रह्मवादिनो भवति कृतं भवति ब्रह्मवादिनः भवति ब्रह्मवादिनो वदन्ति ब्रह्मवादिनो भवति ब्रह्मवादिनो वदन्ति वदन्ति ब्रह्मवादिनो वदन्ति कस्मात् वदन्ति ब्रह्मवादिनो वदन्ति कस्मात् ब्रह्मवादिनः कस्मात् वदन्ति कस्मात् सत्यात् कस्मात् वदन्ति कस्मात् कस्मात् सत्यादेकपात्रा सत्यात् कस्मात् सत्यादेकपात्रा एकपात्रा सत्यादेकपात्रा द्विदेवत्याः एकपात्रा सत्यादेकपात्रा द्विदेवत्याः एकपात्रा गृह्यन्ते एकपात्रा द्विदेवत्या गृह्यन्ते एकपात्रा इत्येकपात्रा गृह्यन्ते द्विदेवत्या गृह्यन्ते त्रिपात्रा गृह्यन्ते द्विदेवत्या गृह्यन्ते त्रिपात्राः देवत्याः गृह्यन्ते त्रिपात्रा गृह्यन्ते त्रिपात्रा हूयन्ते त्रिपात्रा गृह्यन्ते त्रिपात्रा हूयन्ते हूयन्ते त्रिपात्रा हूयन्ते इति हूयन्ते त्रिपात्रा हूयन्ते इति हूयन्ते इति यद्यदिति हूयन्ते इति एकपात्रा एकपात्रा यद्यदेकपात्रा गृह्यन्ते एकपात्रा यद्यदेकपात्रा गृह्यन्ते एकपात्रा गृह्यन्ते तस्मात् गृह्यन्ते एकपात्रा गृह्यन्ते तस्मात् एकपात्रा इत्येकपात्रा गृह्यन्ते तस्मात् गृह्यन्ते तस्मादेकस्तस्मात् गृह्यन्ते तस्मादेकः तस्मादेकोऽन्तरत एकस्तस्मादेकोऽन्तरतः एकोऽन्तरतः प्राणोऽन्तरत एकोऽन्तरतः प्राणः प्राणोऽन्तरतः प्राणो द्विपात्रा प्राणोऽन्तरतः प्राणो द्विपात्रा प्राणो द्विपात्रा हूयन्ते द्विपात्रा प्राणो द्विपात्रा हूयन्ते हूयन्ते त्रिपात्रा हूयन्ते तस्मात् हूयन्ते त्रिपात्रा हूयन्ते तस्मात् तस्मात् हूयन्ते तस्मात् तस्मात् हूयन्ते तस्मात् तस्मात् बहिष्टात् तस्मात् बहिष्टात् बहिष्टात् प्राणा बहिष्टात् बहिष्टात् प्राणाः बहिष्टात् प्राणा बहिष्टात्
भक्पयेतो भक्पयेतद्देवतेभ्यो पूर्वान् पूर्वान् देवतेभ्यो भक्पयेतो देवतेभ्यो भक्पयेतो भक्पयेतद्देवतेभ्यो देवतेभ्यो भक्पयेतो पशुभिः पशुभिः भक्पयेतद्देवतेभ्यो देवतेभ्यो भक्पयेतो पशुभिः देवतेभ्यः पशुभिः भक्पयेतो पशुभिः प्राणान् प्राणान् पशुभिः भक्पयेतो पशुभिः प्राणान् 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 पशुभिः प्राणान् अन्तरन्तः प्राणान् पशुभिः प्राणान् अन्तः प्राणान् प्राणान् अन्तर्दधीतदधीतान्तः प्राणान् प्राणान् अन्तर्दधीतान्तरन्तर्दधीतं प्रमायुकः प्रमायुको दधीतान्तरन्तर्दधीतं प्रमायुकः प्रमायुको दधीतदधीर प्रमायुकः स्यात् स्यात् प्रमायुको दधीतदधीर प्रमायुकः स्यात् प्रमायुकः स्यात् देवत्यानां स्यात् प्रमायुकः स्यात् देवत्यानां देवत्यानां स्यात् देवत्यानां भक्षयित्वा देवत्यानां स्यात् देवत्यानां भक्षयित्वा देवत्यां भक्षयित्वेडामिडां भक्षयित्वा देवत्यां भक्षयित्वेडामिडां भक्षयित्वा भक्षयित्वेडामुपोपेडां भक्षयित्वा भक्षयते प्राणान् प्राणान् भक्षयते प्राणानेवैव प्राणानेवैव प्राणानेवात्मन्नात्मन्नेव प्राणान्नेवात्मन्नेवैवात्मन् धित्वा धित्वात्मन्नेवैवात्मन् धित्वा पशोन् धित्वा मैत्रावर्णश्रोत्रं मैत्रावर्णो मैत्रावर्णश्रोत्रमाश्रिनः आश्रिनश्रोत्रं मैत्रावर्णो मैत्रावर्णश्रोत्रमाश्रिनः आश्रिनश्रोत्रमाश्रिनः पुरस्तादाश्रिनश्रोत्रमाश्रिनः पुरस्तादैन्द्रवायवमेन्द्रवायवं पुरस्तादैन्द्रवायवं पुरस्तादैन्द्रवायवं भक्षयति भक्षयत्यैन्द्रवायवं पुरस्तादैन्द्रवायवं भक्षयत्यैन्द्रवायवं भक्षयति तस्मात् भक्षयत्यैन्द्रवायवमेन्द्रवायवं भक्षयति तस्मात् भक्षयति तस्मात् पुरस्तात् तस्मात् भक्षयति तस्मात् पुरस्तात् वाचा पुरस्तात् तस्मात् वाचा वाचा वदति वाचा पुरस्तात् वाचा वदति पुरस्तात् वदति वाचा वदति पुरस्तात् मैत्रावरुणं पुरस्तात् वदति पुरस्तात् मैत्रावरुणं पुरस्तात् मैत्रावरुणं तस्मात् मैत्रावरुणं पुरस्तात् मैत्रावरुणं तस्मात् मैत्रावरुणं तस्मात् पुरस्तात् तस्मात् मैत्रावरुणं तस्मात् पुरस्तात् मैत्रावरुणमिति मैत्रावरुणं पुरस्तात् चक्षुषा पुरस्तात् तस्मात् पुरस्तात् चक्षुषा चक्षुषा पुरस्तात्
चक्षुषा पश्यति पश्यति चक्षुषा पुरस्तात् पुरस्तात् चक्षुषा पश्यति चक्षुषा पश्यति पश्यति चक्षुषा चक्षुषा पश्यति सर्वतः सर्वतः पश्यति चक्षुषा चक्षुषा पश्यति सर्वतः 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 पश्यति पश्यति सर्वतः परिहारं परिहारकं सर्वतः पश्यति पश्यति सर्वतः परिहारं सर्वतः परिहारं परिहारकं सर्वतः सर्वतः परिहारमाश्रितमाश्रितं परिहारकं सर्वतः सर्वतः परिहारमाश्रितं परिहारमाश्रितमाश्रितं परिहारं परिहारमाश्रितं तस्मात् तस्मादाश्रितं परिहारं परिहारमाश्रितं तस्मात् परिहारमिति परिहारम् आश्रितं तस्मात् तस्मादाश्रितमाश्रितं तस्मात् सर्वतः सर्वतस्तस्मादाश्रितमाश्रितं तस्मात् सर्वतः सर्वतः सर्वतस्तस्मात् तस्मात् सर्वतः श्रोत्रेण श्रोत्रेण सर्वतस्तस्मात् तस्मात् सर्वतः श्रोत्रेण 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 सर्वतः सर्वतः श्रोत्रेण शृणोति शृणोति श्रोत्रेण सर्वतः सर्वतः श्रोत्रेण शृणोति श्रोत्रेण शृणोति शृणोति श्रोत्रेण श्रोत्रेण शृणोति प्राणाः प्राणाः शृणोति श्रोत्रेण श्रोत्रेण शृणोति प्राणाः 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 शृणोति शृणोति प्राणा वै वै प्राणाः शृणोति शृणोति प्राणा वै प्राणाः प्राणा वा एते वै प्राणाः प्राणा वा एते प्राणानि प्राणाः एते वै वा एते गच्छते वै वा एते गच्छते एते गच्छते वत्यागतेत एते गच्छते वत्याः गच्छते वत्या अरिक्तानि रिक्तानि वत्या गच्छते वत्या अरिक्तानि अरिक्तानि रिक्तानि वत्या वत्या अरिक्तानि पात्राणि पात्राणि अरिक्तानि वत्या वत्या अरिक्तानि पात्राणि रिक्तानि पात्राणि पात्राणि रिक्तानि रिक्तानि पात्राणि साधयति साधयति पात्राणि रिक्तानि रिक्तानि पात्राणि साधयति पात्राणि साधयति साधयति पात्राणि पात्राणि साधयति तस्मात् तस्मात् साधयति पात्राणि पात्राणि साधयति तस्मात् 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 साधयति साधयति तस्मात् रिक्तास्तस्मात् साधयति साधयति तस्मात् रिक्तास्तस्मात् तस्मात् रिक्तान्तरतो रिक्तास्तस्मात् तस्मात् रिक्तान्तरतः रिक्तान्तरतो रिक्ता रिक्तान्तरतः प्राणाः प्राणान्तरतो रिक्ता रिक्तान्तरतः प्राणाः प्राणान्तरतो प्राणायतोलितः प्राणान्तरतो प्राणायतः प्राणायतोलितः प्राणाः प्राणायतः खलु खलुगितः प्राणाः प्राणायतः खलु खलु वै वै खलुगितो यतः खलु वै वै खलु खलु वै यज्ञस्य यज्ञस्य वै खलु खलु वै यज्ञस्य यज्ञस्य वै वै यज्ञस्य विततस्य विततस्य यज्ञस्य वै वै यज्ञस्य विततस्य यज्ञस्य विततस्य विततस्य यज्ञस्य यज्ञस्य विततस्य न विततस्य यज्ञस्य यज्ञस्य विततस्य न विततस्य विततस्य न क्रियते क्रियते न विततस्य विततस्य न क्रियते तस्य विततस्य क्रियते न क्रियते तत् क्रियते न क्रियते तत् क्रियते क्रियते तदन्मनु तत् क्रियते क्रियते तदनु तदनु यज्ञं यज्ञमनु तत्तदनु यज्ञं यज्ञमन्मनु यज्ञं रक्षागं रक्षागं यज्ञमन्मनु यज्ञं रक्षागं रक्षागं यज्ञं यज्ञं रक्षागस्य वा रक्षागं यज्ञं यज्ञं रक्षागस्य वा रक्षागं रक्षागस्य वा चरन्त्यव रक्षागं रक्षागस्य वा चरन्ति चरन्ति चरन्त्यवाव चरन्ति यद्यच्चरन्त्यवाव चरन्ति यद्यच्चरन्ति चरन्ति यदरिक्तानि यच्चरन्ति चरन्ति यदरिक्तानि रिक्तानि यद्यरिक्तानि पात्राणि पात्राणि रिक्तानि यद्यरिक्तानि पात्राणि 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 रिक्तानि पात्राणि साधयति साधयति पात्राणि रिक्तानि पात्राणि साधयति साधयति पात्राणि पात्राणि साधयति क्रियमाणं क्रियमाणकं साधयति पात्राणि पात्राणि साधयति क्रियमाणकं साधयति साधयति क्रियमाणमेवैव क्रियमाणकं साधयति क्रियमाणमेव क्रियमाणमेव तत्तदेव क्रियमाणमेव तत्तदेवैव तद्यज्ञस्य यज्ञस्य तदेवैव तद्यज्ञस्य यज्ञस्य तत्तद्यज्ञस्य शजे शजे यज्ञस्य तत्तद्यज्ञस्य शजे यज्ञस्य शजे रक्षसागं शजे यज्ञस्य शजे रक्षसागं शजे शजे रक्षसामनन्वचाराजानन्वचाराज रक्षसागं शजे शजे रक्षसामनन्वचाराज रक्षसागं
रक्षसावरणमवचाराय दक्षिणस्य दक्षिणस्यानन्मवचाराय रक्षसावरणमवचाराय दक्षिणस्यानन्मवचाराय दक्षिणस्यानन्मवचाराय दक्षिणस्य हविद्धानस्य हविद्धानस्य दक्षिणस्यानन्मवचाराय दक्षिणस्य हविद्धानस्य नमो अवचाराय दक्षिणस्य हविद्धानस्य हविद्धानस्य दक्षिणस्य दक्षिणस्य हविद्धानस्योत्तरस्यामुत्तरस्यामुत्तरस्य दक्षिणस्य दक्षिणस्य हविद्धानस्योत्तरस्यामुत्तरस्यामुत्तरस्यामुत्तरस्य हविद्धानस्यामुत्तरस्यामुत्तरस्यामुत्तरस्यामुत्तरस्य हविद्धानस्यामुत्तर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 स्
तन्यां साधगति साधगति वक्तन्यां वक्तन्यां साधगति वाचि वाचि साधगति वक्तन्यां वक्तन्यां साधगति वाचि साधगति साधगति वाच्ये वैव वाचि साधगति साधगति वाच्ये वाच्येवैव वाचि वाच्येव वाचं वाचमेव वाचि वाच्येव वाचम् एव वाचं वाचमेवैव वाचं दधाति दधाति वाचमेवैव वाचं दधाति वाचं दधाति वाचं वाचं
तावप्रोतां तौ तावप्रोतां परं परमप्रोतां तौ तावप्रोतां परमप्रोतां परं परमप्रोतामप्रोतां परं प्रणामहे प्रणामहे परमप्रोतामप्रोतां परं प्रणामहे प्रणामहे परं परं प्रणामहे ग्रहौ ग्रहौ प्रणामहे परं परं प्रणामहे ग्रहौ ग्रहौ प्रणामहे प्रणामहे ग्रहावेव ग्रहौ प्रणामहे प्रणामहे ग्रहावेव ग्रहौ ग्रहावेव नौनावेव ग्रहौ ग्रहावेव नौनावेव नामत्रात्मनावेव नामत्रात्मनौ नामत्राप्यप्यत्र नौनामत्रापि प्राप्यप्यत्रात्रापि विद्येतामप्यत्रामप्यत्रात्रापि विद्येतामप्यपि गृह्येतामिति गृह्येतामप्यपि गृह्येतामिति ताभ्यामिति गृह्येतामिति ताभ्यामेतौ शुक्रामंथिनौ शुक्रामंथिना वेतौ ताभ्यामेतौ शुक्रामंथिनौ शुक्रामंथिना वेतौ शुक्रामंथिना वगृह्णन् गृह्णन् शुक्रामंथिना वेतौ शुक्रामंथिना वगृह्णन् गृह्णन् शुक्रामंथिनौ शुक्रामंथिना वगृह्णन् तदस्पतो गृह्णन् शुक्रामंथिनौ शुक्रामंथिना वगृह्णन् तदस्पतो शुक्रामंथिनौ गृह्णन् तदस्पतो गृह्णन् ततो देवास्पतो गृह्णन् ततो देवास्ततस्ततो देवा भवन् देवास्ततस्ततो देवा भवन् परा भवन् देवा भवन् परा भवन् परासुरा परा भवन् परासुरा परासुरायस्य यस्यासुरा यस्यैवं विदुषः विदुष एवमेवं विदुषः शुक्रामंथिनौ विदुष एवमेवं विदुषः शुक्रामंथिनौ विदुषः शुक्रामंथिनौ गृह्येते शुक्रामंथिनौ विदुषः शुक्रामंथिनौ गृह्येते शुक्रामंथिनौ गृह्येते भवति गृह्येते शुक्रामंथिनौ गृह्येते भवति शुक्रामंथिनौ भवति गृह्येते भवत्यात्मना भवति गृह्येते भवत्यात्मना आत्मना भवति भवत्यात्मना परात्मना भवति भवत्यात्मना परात्मना परास्यास्य परात्मना परास्यास्य भ्रातृव्योस्य परापरास्य भ्रातृव्योस्यास्य भ्रातृव्यो भवति भ्रातृव्योस्यास्य भ्रातृव्यो भवति भ्रातृव्यो भवति तौ भवति भ्रातृव्यो भवति तौ देवास्तौ भवति तौ देवास्तौ तौ देवा अपनुद्य देवास्तौ तौ देवा अपनुद्य देवा अपनुद्यात्मन आत्मने पनुद्य देवा अपनुद्यात्मने आत्मने पनुद्यात्मन इंद्रायेन्द्रायात्मने पनुद्यात्मन इंद्राय इंद्रायेन्द्रायात्मन आत्मन इंद्रायाजुहवरजुहवरिन्द्रायात्मन आत्मन इंद्रायाजुहवरजुहवरिन्द्रायेन्द्रायाजुहवरपनुत्तावजुहवरिन्द्रायेन्द्रायाजुहवरपनुत्तावजुहवरजुहवरपनुत्तौ षण्डामर्कौ सह षण्डामर्कौ सह षण्डामर्कौ सह मुना सह षण्डामर्कौ सह मुना सह मुनेति यमुना सह मुनेति मुनेति ब्रूयादित्यमुनामुनेति ब्रूयादिति ब्रूयाद्यय्यं ब्रूयादिति ब्रूयाद्यं ब्रूयाद्यं दृश्याद्यं ब्रूयाद्यं दृश्याद्यं दृश्याद्यमेवैवयं दृश्याद्यमेव द्वेष्ट्येवैवयं द्वेष्ट्येवैवयं
वैवद्वेष्टितेन तेन द्वेष्ट्ये वैवद्वेष्टितेन द्वेष्टितेनैनावेनौ तेन द्वेष्टितेनैनौ तेनैनावेनौ तेन तेनैनौ सह सहैनौ तेन तेनैनौ सह सहैनावेनौ सह पापसहैनावेनौ सह सह पनुदते नुदते सह सह पनुदते नुदते पापनुदते सनुदते पापनुदते सह सनुदते नुदते सप्रथमः प्रथमः सनुदते नुदते सप्रथमः प्रथमः संकृतिः संकृतिः प्रथमः संकृतिः संकृतिः प्रथमः संकृतिः विश्वकर्मा संकृतिः प्रथमः संकृतिः विश्वकर्मा संकृतिः विश्वकर्मेति विश्वकर्मा संकृतिः विश्वकर्मेति विश्वकर्मेति विश्वकर्मा विश्वकर्मेत्येवेति विश्वकर्मा विश्वकर्मेत्येव विश्वकर्मा देवैवेति देवैनावेना देवेति देवैनौ भात्मन आत्मन एना भात्मने एनावात्मन आत्मन एनावेनावात्मन इन्द्रायेन्द्रायात्मन एनावेनावात्मन इंद्रायेन्द्रायात्मन आत्मन इंद्राया जुहबुरिन्द्रायात्मन आत्मन इंद्राया जुहबुरिन्द्रायेन्द्राया जुहबुरिन्द्र इन्द्रो जुहबुरिन्द्रायेन्द्राया जुहबुरिन्द्रः इंद्रो जुहबुरिन्द्रोहि इन्द्रोच्येतानि चेतानि रूपाणि रूपाण्येतानि रूपाणि करिक्रत् रूपाण्येतानि रूपाणि करिक्रत् रूपाणि करिक्रदचरत् रूपाणि करिक्रदचरत् दसौ वैवा असावचरदसौ वै असावसौ वा आदित्यः आदित्यो वा असावसौ वा आदित्यः आदित्यो वैवा शुक्र आदित्यो वैवा आदित्य शुक्रः शुक्र आदित्य चंद्रमा शुक्र आदित्य चंद्रमा शुक्र चंद्रमा मंथी चंद्रमा शुक्र चंद्रमा मंथी चंद्रमा मंथ विगृह्य मंथी चंद्रमा मंथ विगृह्य मंथ विगृह्य प्रांचा विगृह्य मंथी मंथ विगृह्य प्रांचौ विगृह्य प्रांचौ निर्निष्प्रांचा विगृह्य प्रांचौ निर्निष्प्रांचौ प्रांचौ निष्क्रामतः क्रामतो निष्प्रांचौ प्रांचौ निष्क्रामतः क्रामतो तस्मात् क्रामतो तस्मात् क्रामतः प्रांचौ तस्मात् क्रामतः तस्मात् प्रांचौ तस्मात् प्रांचौ यन्तौ प्रांचौ तस्मात् प्रांचौ यन्तौ प्रांचौ ननयन्तौ प्रांचौ यन्तौ न पश्यन्ति नयन्तौ न पश्यन्ति न पश्यन्ति प्रत्यञ्चौ पश्यन्ति न पश्यन्ति प्रत्यञ्चौ पश्यन्ति प्रत्यञ्चावावृत्यावृत्य प्रत्यञ्चौ पश्यन्ति प्रत्यञ्चावावृत्यावृत्य प्रत्यञ्चावावृत्य जुहुतो आवृत्य प्रत्यञ्चौ प्रत्यञ्चावावृत्य जुहुतः आवृत्यावृत्य जुहुतस्तस्मात् जुहुत आवृत्यावृत्य जुहुतस्तस्मात् तस्मात् जुहुतस्तस्मात् प्रत्यञ्चौ तस्मात् जुहुतस्तस्मात् प्रत्यञ्चौ तस्मात् प्रत्यञ्चौ यन्तौ प्रत्यञ्चौ तस्मात् प्रत्यञ्चौ यन्तौ यन्तौ पश्यन्ति यन्तौ प्रत्यञ्चौ यन्तौ पश्यन्ति यन्तौ पश्यन्ति चक्षुषी पश्यन्ति यन्तौ पश्यन्ति चक्षुषी पश्यन्ति चक्षुषी वै चक्षुषी पश्यन्ति चक्षुषी वै चक्षुषी वा एते वै चक्षुषी वा एते चक्षुषी एते वै वा एते यज्ञस्य वै वा एते यज्ञस्य
एते यज्ञस्य यज्ञस्यैते एते यज्ञस्य यज्ञस्यैते एते यज्ञस्य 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 यच्छुक्रामन्थिनौ शुक्रामन्थिनौ यज्ञस्य यज्ञस्य यच्छुक्रामन्थिनौ शुक्रामन्थिनौ शुक्रामन्थिनौ नासिका नासिका शुक्रामन्थिनौ शुक्रामन्थिनौ नासिका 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 शुक्रामन्थिनौ शुक्रामन्थिनौ नासिकोत्तरवेदिरुत्तरवेदिर्नासिका शुक्रामन्थिनौ शुक्रामन्थिनौ नासिकोत्तरवेदि शुक्रामन्थिनाविदि शुक्रामन्थिनौ नासिकोत्तरवेदिरुत्तरवेदिर्नासिका नासिकोत्तरवेदिरभितोभित उत्तरवेदिर्नासिका नासिकोत्तरवेदिरभितः उत्तरवेदिरुत्तरवेदिरभितः परिक्रम्य परिक्रम्याभित उत्तरवेदिरुत्तरवेदिरभितः परिक्रम्य परिक्रम्य परिक्रम्याभितोभितः परिक्रम्य जुहुतो जुहुतः परिक्रम्याभितोभितः परिक्रम्य जुहुतः जुहुतः परिक्रम्य परिक्रम्य जुहुतस्तस्मात् तस्मात् जुहुतः परिक्रम्य परिक्रम्य जुहुतस्तस्मात् परिक्रम्येति परिक्रम्य तस्मात् जुहुतो जुहुतस्तस्मादभितोभितस्तस्मात् जुहुतो जुहुतस्तस्मादभितः तस्मादभितो नासिकामभितस्तस्मात् तस्मादभितो नासिकामभितो नासिकान् चक्षुषी चक्षुषी नासिकामभितो नासिकान् चक्षुषी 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 नासिकान् चक्षुषी तस्मात् चक्षुषी नासिकान् चक्षुषी तस्मात् चक्षुषी चक्षुषी तस्मात् नासिकया तस्मात् चक्षुषी तस्मात् नासिकया तस्मात् नासिकया चक्षुषी नासिकया तस्मात् नासिकया चक्षुषी नासिकया चक्षुषी विधते चक्षुषी नासिकया चक्षुषी विधते चक्षुषी विधते सर्वतः सर्वतो विधते चक्षुषी विधते सर्वतः सर्वतो विधते सर्वतः परि सर्वतो विधते सर्वतः परि सर्वतः परिक्रामतः परि सर्वतः परिक्रामतः परिक्रामतो रक्षसां क्रामतः परिक्रामतो रक्षसां क्रामतो रक्षसामपहत्यै रक्षसां क्रामतो रक्षसामपहत्यै रक्षसामपहत्यै देवा अपहत्यै रक्षसामपहत्यै देवा अपहत्यै देवा वै देवा अपहत्यै देवा वै देवा वै गाया वै देवा वै या प्राचीराहुति विस्ता
पता भिस्ता गिस्ता गिस्ता भिरपा भिरपा पता भिस्ता भिरपानुदन्ता पता भिस्ता भिरपानुदन्ता पानुदन्ता पापानुदन्त प्राची प्राचीरुदन्ता पापानुदन्त प्राची प्राचीरुदन्तानुदन्त प्राचीरन्या अन्या प्राचीरनुदन्तानुदन्त प्राचीरन्या प्राचीरन्या प्राची प्राचीरन्या आहुतय आहुतयोन्या प्राची प्राचीरन्या आहुतयः आहुतयोन्या अन्या आहुतयो हूयन्ते हूयन्त आहुतयोन्या अन्या आहुतयो हूयन्ते हूयन्ते हूयन्त आहुतय आहुतयो हूयन्ते प्रत्यञ्चौ प्रत्यञ्चौ हूयन्त आहुतय आहुतयो हूयन्ते प्रत्यञ्चौ आहुतयित्या हूयन्ते प्रत्यञ्चौ प्रत्यञ्चौ हूयन्ते हूयन्ते प्रत्यञ्चौ शुक्लावन्थिनौ शुक्लावन्थिनौ प्रत्यञ्चौ हूयन्ते हूयन्ते प्रत्यञ्चौ शुक्लावन्थिनौ शुक्रावन्थिनौ शुक्रावन्थिनौ प्रत्यञ्चौ प्रत्यञ्चौ शुक्रावन्थिनौ पश्चात् पश्चात् शुक्रावन्थिनौ प्रत्यञ्चौ प्रत्यञ्चौ शुक्रावन्थिनौ शुक्रावन्थिनौ पश्चात् पश्चात् शुक्रावन्थिनौ शुक्रावन्थिनौ पश्चात् च पश्चात् शुक्रावन्थिनौ शुक्रावन्थिनौ पश्चात् शुक्रावन्थिनौ पश्चात् च पश्चात् पश्चात् चैवैव च पश्चात् पश्चात् चैव पुरस्तात् पुरस्तादेव चैव पुरस्तात् पुरस्तादेवैव पुरस्तात् च पुरस्तादेवैव पुरस्तात् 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 जगमानो यजमानश्च पुरस्तात् पुरस्तात् जगमानो यजमानश्च जगमानो भ्रातृव्यान् भ्रातृव्यान् यजमानश्च जगमानो भ्रातृव्यान् भ्रातृव्यान् यजमानो यजमानो भ्रातृव्यान् भ्रातृव्यान् यजमानो यजमानो भ्रातृव्यान् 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 प्रणुदते नुदते भ्रातृव्यान् भ्रातृव्यान् प्रणुदते प्रणुदते तस्मात् तस्मात् नुदते प्रणुदते तस्मात् तस्मात् नुदते नुदते तस्मात् पराची पराची तस्मात् नुदते नुदते तस्मात् पराची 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 तस्मात् तस्मात् पराची प्रजा प्रजा पराची तस्मात् तस्मात् पराची प्रजा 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 पराची पराची प्रजा प्रजा पराची पराची प्रजा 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 प्रवीयन्ते वीयन्ते प्रजा प्रजा प्रवीयन्ते प्रजा वीयन्ते प्रवीयन्ते प्रतीची प्रतीची वीयन्ते प्रवीयन्ते प्रतीची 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 वीयन्ते वीयन्ते प्रतीची जायन्ते जायन्ते प्रतीची वीयन्ते वीयन्ते प्रतीची जायन्ते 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 प्रतीची प्रतीची जायन्ते शुक्रावन्थिनौ शुक्रावन्थिनौ जायन्ते प्रतीची प्रतीची जायन्ते शुक्रावन्थिनौ जायन्ते शुक्रावन्थिनौ शुक्रावन्थिनौ जायन्ते जायन्ते शुक्रावन्थिनौ वै वै शुक्रावन्थिनौ जायन्ते जायन्ते शुक्रावन्थिनौ वै शुक्रावन्थिनौ वै वै शुक्रावन्थिनौ शुक्रावन्थिनौ वा अन्वनो वै शुक्रावन्थिनौ शुक्रावन्थिनौ वा शुक्रावन्थिनामिति शुक्रावन्थिनौ अन्वनो वै वा अनुप्रजा प्रजा अनु वै वा अनुप्रजा प्रजा प्रजा अन्मनु प्रजा प्रजा अन्मनु प्रजा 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 जायन्ते जायन्ते प्रजा प्रजा जायन्ते प्रजा जायन्ते प्रजायन्ते त्रिरत्रिर्जायन्ते प्रजायन्ते त्रि जायन्ते त्रिरत्रिर्जायन्ते जायन्ते त्रिश्च धात्रिर्जायन्ते जायन्ते त्रिश्च त्रिरत्रिष्टाद्या आद्याश्चात्रिरत्रिष्टाद्या आद्या आद्याश्चाद्या आद्याश्चस्वीरा स्वीराश्चाद्या आद्याश्चस्वीरा स्वीराश्चस्वीरा प्रजा प्रजा स्वीराश्चस्वीरा प्रजा प्रजा स्वीरा स्वीरा प्रजा प्रजनयन् प्रजनयन् प्रजा स्वीरा स्वीरा प्रजा प्रजनयन्ते प्रजनयन् प्रजनयन् प्रजा प्रजनयन् परि परि प्रजनयन् प्रजा प्रजनयन् परि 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 प्रजनयन् प्रजनयन् परि परि प्रजनयन् परि
परिपरिः शुक्रः शुक्रैः परिपरिः शुक्रः शुक्रशोदिशा शुक्रशोदिशा शुक्रैः शुक्रशोदिशा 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 सुप्रजा सुप्रजा शुक्रशोदिशा शुक्रशोदिशा सुप्रजा शुक्रशोदिशा सुप्रजा शुक्रशोदिशा शुक्रशोदिशा सुप्रजा पुला सुप्रजा शुक्रशोदिशा शुक्रशोदिशा सुप्रजा पुला Grazie.